ஸ்ரீமன் நாராயணேயம் தசக்கம் நாற்பத்தி ஆறு ஸ்ரீ கிருஷ்ணசிய வதனே யசோதையா லோகா தர்ஷனம் கண்ணனின் வாயில் யசோதை பிரபஞ்சம் பார்த்தது ஸ்ரீஹரையே கோவிந்த கோவிந்தா अयि देव पुरा किल त्वयि स्वयमुत्थानशये स्तनन्दये परिजृम्बणतो व्यपावृते वदने विश्वमचष्टवल्लवी पुनरप्यत बालकैः समम् त्वयि लीलानि रते जगत्पते फलसञ्चय वञ्चन कृदा तव मृद्भोजनमूचुरर्बकाः अयि ते प्रलया विभो क्षितितो यादि समस्त बक्षिणः मृदुपाषनतो रुजा भवेदिति भीता जननी चुकोपसा अयि दुर्विनयात्मक त्वया किमु मृत्सा बतवत्स भक्षिता इति मातृगिरं चिरम् विभो विततां त्वम् प्रति जग्षे हसन् अयिते सकलैर्विनिश्चिते विमतिश्चेद्वदनं विदार्यताम् इति मातृविभत्सितो मुखम् विकसत् पद्मनिबं व्यदारयः अपि मृल्लवदर्शनोत्सुकाम् जननीं तां बहु तर्पयन् पृथिवीम् निकिलाम् न केवलं भुवनान्यप्यखिलान्यदीदृशः कुहचिद्वनमम्बुदि क्वचित् क्वचिदब्रम् कुखचिद्रसातलम् अनुजा दणुजा क्वचित् सुरा ददृशे किं न तदा त्वदानने कलशाम्बुदिशायिनं पुनः परवैकुण्ठपदादिवासिनम् स्वपुरश्च निजार्भकात्मकम् कथिदा त्वां न ददर्शसा मुखे विकसद् मुकोदरे ननु ोऽपि तथा विदाननः अनया स्फुटमीक्षितो भवाननवस्थाम् जगताम्बतातनो धृतदियं तदा क्षणं जननी तां प्रणयेन मोहयन् स्तनमम्बदिशेत्युपासजन् भगवन् अद्भुतबाल पाहि श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द